दिव्याह्यात्मविभूतयः यावैर्विभूतिरल्लोकान् मां साप्यात्यसिष्टसि कथं विद्यामहं योगे मां सदा परिचिन्तयन् केषु केषु च भावेषु सिद्ध्योऽसि भगवन्मया विस्मरेणात्मनो योगं विभूतिं च सनातना भूयः कथयतु तन्मे शृण्वतो नास्ति निर्वृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राणान्यथा पुरुस्तेष्ट नास्त्यन्तो विस्तरस्य मे अहमात्मा भूताकेश सर्वभूतसयस्थितः अहमादिष्टमत्यं च भूतानामन्ते एव च आदित्यानामहं विष्णुः ज्योतिषामलिदं शुमां मरीचिर्मरुतम् अस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनस्तस्मि भूतानामस्मि चेतना रुद्राणां शङ्करस्तस्मि वित्तेषु यक्षसा वसूनां पादकस्तस्मि मेरुश्रीकरिणामहं पुरोरसां च मुख्यं मां वित्तिपाठबृहस्पतिं सेनानीनामहं सन्दः सहसामस्मि सागरः ऋषीणां बृहरं गिरामस्मेधलक्षरं यज्ञानां दपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां मेधस्सीनां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः विद्धिमानदुर्भवान् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं पञ्चम मेरुराणामस्मि कामरुके फलितस्तस्मि खण्डत्वः सर्पाणामस्मि वासुकी अनन्तस्तस्मि नागानां वर्णोऽयं सामहं पृथिनामर्यमाचास्मि यमासाम्यमतामहं प्रह्लादस्तास्मि दैत्यानां कालकलेतामहं मृगाणां